अस्माकमिदानीं पूर्वपक्षी वदति यत्र व्यङ्ग्यार्थः किञ्चिदपि न प्रदीयते तादृशं काव्यं ध्वनौ मा अन्तर्भवतु, किन्तु केषुचित् काव्येषु व्यङ्ग्यार्थः अस्ति, ते अस्माभिः अलङ्काराः इति स्वीकृताः सन्ति। समासोक्तिः, दीपकं, रूपकम् इत्यादि अलङ्काराः, अलङ्कारेषु व्यङ्ग्यस्पर्शः। अतः त्वया उक्तः ध्वनिः तादृश अलङ्कारेषु अन्तर्भवतु, पृथक् काव्यत्वं मास्तु इति पूर्वपक्षी पृष्टवान्। तदा कथयति एवं न भवति, अस्माकमेवमस्ति वाच्यः अर्थः गुणीकृतात्मा, शब्दः गुणीकृताभिधेयः। तत् शब्दः स्वम् अर्थम् अप्रधानीकरोति, अर्थः स्वमेव अप्रधानीकरोति, तथा कृत्वा अन्यमर्थं व्यञ्जयति। किन्तु अलङ्कारस्थले वाच्यार्थः स्वयम् अप्रधानः सन् न तिष्ठति, स्वयं प्रधानः सन् तिष्ठति। अत एव अलङ्कारत्वम्। यत्र व्यङ्ग्यः अर्थ एव प्रधानः तत्र ध्वनित्वम्। रूपकाद्यलङ्कारे अपि व्यङ्ग्यार्थः अस्ति, किन्तु वाच्ये एव अस्माकं चित्तस्य विश्रान्तिः भवति। वाच्यः एव प्रधानः, वाच्ये एव चमत्कारकारी इत्यनुभवः भवति। चित्तविश्रान्तिः वाच्ये भवति। मुखं चन्द्रः इति प्रयोगे सति मुखं चन्द्र इव अस्ति इत्याकारकव्यङ्ग्यार्थापेक्षया मुखं चन्द्रः इति अभेद आरोपः एव चमत्कारकारी भवति। ततः व्यङ्ग्यार्थापेक्षया वाच्या चमत्कारः इति कृत्वा सहृदयाः वाच्ये एव पर्यन्ते तिष्ठन्ति। तर्हि वाच्यः प्रधानः इति स्थितम्। किन्तु ध्वनिकाव्यं न तादृशम्। समासोक्तादयः अलङ्काराः तेषु व्यङ्ग्यार्थः अस्ति, किन्तु चमत्कारकारी न भवति, वाच्य एव प्रधानः। तदिदानीम् अस्माकमस्ति समासोक्तौ तावत् समासोक्ति इति कश्चित् अलङ्कारः, तत् लक्षणम् एष एव विवृतवान् अस्ति। पश्यामः। उपोढरागेण विलोलतारकं तथा गृहीतं शशिना निशामुखं यथा समस्तं तिमिरांशुकं तया पुरोऽपि रागात् गलितं न रक्षितम्। एतत् वाल्मीकिरामायणस्य पद्यम्। तत् किष्किन्धाकाण्डस्य अन्ते भवति। आसीत् खलु तत् उपोढरागेण विलोलतारकम्। संस्कृतसाहित्ये आसीत्, संस्कृतसाहित्ये सत्यम्। उपोढरागेण विलोलतारकं तथा गृहीतं शशिना निशामुखं यथा समस्तं तिमिरांशुकं तया पुरोऽपि रागात् गलितं। सन्ध्यायाः वर्णनं तत्र अस्ति रामायणे। सन्ध्याकालस्य इदं वर्णनम्। उपोढरागेण शशिना विलोलतारकं निशामुखं तथा गृहीतम्। उपोढरागेण, उपोढरागः नाम धृतरागः, रागः रक्तवर्णः। सन्ध्याकाले रक्तवर्णः यः भवति तस्य नाम अस्य रागः उपोढरागः। उपोढः धारितः, धृतः, धृतः रागः येन सह धृतराग अर्थात् रागवर्णवान् इत्यर्थः। तादृशः चन्द्रः शशि उपोढरागेण रक्तवर्णं धारयता शशिना चन्द्रेण विलोलतारकं निशामुखं तथा गृहीतम्। चञ्चल
तारकायुक्तम्। तारका नाम नक्षत्रं। तारा नक्षत्रं स्वयमेव एवं भवति खलु। विलोलतारकं चञ्चलनक्षत्रयुक्तं निशामुखं रात्रि प्रारंभः अर्थात् संध्याकाल सायं संध्याकाल निशामुखं रात्रेरारंभः निशामुखं शशिना तथा गृहीतम् चंद्रेण तथा गृहीतम्। चंद्रोदयः जायमानः अस्ति। सायंकाले चंद्रोदयः जायमानः अस्ति। सः चंद्रेण निशायाः मुखं तथा गृहीतम्। यथा समस्तं तीरांशुकं तया पुरोऽपि रागात् गलितं न लक्षितम्। तया संख्यया न निशया रागकारणात् रागः रक्तिमा तत्कारणात् पुरस्तादेव गलितं पतितं तिमिरांशुकं समस्तं तिमिरांशुकं वस्त्ररूपी तमः। तिमिरम अंशुकम इव अंशुकम नाम वस्त्रम तिमिरांशुकम वस्त्ररूपी तमः यत् तत् पुरः साक्षात् पुरस्तादेव गलितं न लक्षितम्। वस्त्रतुल्यं तमः तत् पुरस्तादेव गलितं न लक्षितं। किं कारणमस्ति? रागः। चंद्रस्य रागः तथा आसीत् रक्तवर्णः। चंद्रः किञ्चित् रक्तवर्णः भवति सन्ध्याकाले। एवं अर्थः अत्र यतोहि प्रसङ्गः अस्ति सन्ध्यावर्णनः। सन्ध्याकाले सूर्यास्तवर्णनं क्रियते, चन्द्रोदयवर्णनं च क्रियते। उभयोऽपि अस्ति। कुमारसम्भवे सूर्यास्तं वर्णयित्वा चन्द्रोदयं वर्णयति। वाल्मीकिरामायणेपि तथा अस्ति। उपोधरागेण शशिना रक्तवर्णधारिणा चन्द्रेण विलोलतारकं श्यामकं चञ्चलनक्षत्रयुक्तं रात्रिमुखम् अर्थात् सन्ध्याकालः स पूर्वदिक् इत्यर्थः। तथा गृहीतं यथा निशया तत् अंधकाररूप वस्त्रम् अत न वस्त्रतुल्य अंधकारः पुरस्तादेव गलितः। चन्द्रकान्तिः सर्वत्र प्रसरति चेत् किं भवति? अंधकारः गच्छति। गलितः पतितः अंधकारः न लक्षितः तया। चंद्रस्य प्रकाशः तथा तीव्रः। अत्र समासोक्तिः अस्ति इति उच्यते। समासोक्तिः नाम संक्षेपेण प्रस्तुतस्य अप्रस्तुतस्य च कथनं समासोक्तिः। समासानां संक्षेपः। संक्षेपेण प्रस्तुतस्य अप्रस्तुतस्य च अर्थस्य प्रस्तावः क्रियते। अत्र समासोक्तिः परिस्फूर्तिः प्रस्तुते प्रस्तुतस्य चेत् इति चन्द्रालोके लक्षणम्। अत्र प्राचीनं किमपि भिन्नं लक्षणं लोचने उद्धृतम्। यत्रोक्तौ गम्यतेऽन्योऽर्थः तत्समानैः विशेषणैः सा समासोक्तिरुदिता संक्षिप्तार्थतया बुधैः। यत्र समानैः विशेषणैः अप्रस्तुतः अर्थः गम्यते। विशेषण
सामर्थ्यात् अप्रस्तुतः अर्थः प्रस्तुतार्थेन साकं गम्यते। तत् प्रस्तुतः अर्थस्तु उच्यते, अप्रस्तुतः अर्थः समान विशेषण सामर्थ्यात् गम्यते। तत्र समासोक्ति अलङ्कारः भवति। प्रस्तुतः अर्थः उच्यते किन्तु प्रस्तुतार्थप्रतिपादक पदैः अन्यः अर्थः गम्यते समान विशेषणत्वात्। प्रस्तुतस्य अप्रस्तुतस्य च अर्थः प्रस्तुतः अप्रस्तुतस्य अर्थः पृथक् पृथक् भिन्नः वस्तुतः, किन्तु विशेषणं समानं, तस्मात् गम्यते। तद् दर्शयति। एवं लक्षणमुक्तमस्ति, लक्षणमात्रम् अस्माभिः स्वीक्रियते। अत्र किं भवति, निशा शशिनोः वर्णने क्रियमाणे नायिका नायिकयोः व्यवहारः आरोपितः अस्ति। निशा चन्द्रयोः नायक नायकयोः व्यवहारः आरोपितः कविना। पश्यतु, उपोढरागेण, रागः नाम आसक्तिः इत्यर्थः, रक्तवर्णः इत्यर्थः भवति चन्द्रः अर्थः। उपोढरागेण शशिना विशेषण साम्यम् अर्थतः श्लिष्टार्थतः अपि सम्भवति, लिङ्गसमानतया अपि भवति। लिङ्गं समानमस्ति चेदपि भवति। शशि अत्र पुल्लिङ्गेन उक्तः अर्थः चन्द्रः, तस्मात् नायकः ततः सूचितो भवति। शशिना चन्द्रेण उपोढरागेण प्रीतिमता चन्द्रे नायकेन इत्यर्थः। निशा इति स्त्रीलिङ्गशब्देन, स्त्रीलिङ्गेन किं भवति, नायिका गम्यते, नायिकायाः मुखम् इति भवति। निशामुखं विलोहतारकं, तारकं नाम नेत्रस्य मध्यभागः, तारकम् इत्युच्यते खलु। विलोलं चञ्चलं, चञ्चलं तारकं यस्य तत् विलोलतारकं निशायाः मुखं, नायिकामुखम्। तत् शशिना गृहीतमस्ति, चन्द्रेण गृहीतमस्ति। चन्द्रः पुल्लिङ्गशब्देन उक्तः अस्ति, तस्मात् नायकः विवक्षितः भवति। कथं गृहीतं, यथा इति दर्शयति। गृहीतौ नाम हस्तेन गृहीतवान् इत्यादिकं भवान् कथं गृहीतं, व्यञ्जनया दर्शयति। यतोहि कवयः व्यङ्ग्यपराः, परोक्षप्रिया इव हि देवाः इति श्रुति। साक्षात् न च साक्षात् कथयन्ति, केवलं तार्किकाः तर्कबुद्धयः साक्षात् कवयः न तथा। रागात् अत्यन्त प्रेम आवेशकारणात् तिमिरांशुकं, तत् तिमिरं नाम अन्धकारः, तिमिरांशुकं तत् तमोरूप वस्त्रम् इत्यर्थः। अर्थात् तिमिरसूचित कृष्णवर्णः यः अस्ति तत् कृष्णवर्णात्मक वस्त्रम् इत्यर्थः। तिमिरांशुकं पुरः रागात् गलितमपि न लक्षितं तया, गलितं पतितं। यदा प्रियतमः मुखं गृहीतवान् तदा प्रेमावेशकारणात् वस्त्रं गलितं, तया न लक्षितम्। मुनिः श्लोकं कृतवान्, मां मा पृच्छति।
सकल संगत्यागी मुनि विरचितवानिदं पद्यम्। कथमस्ति? पुरोऽपि रागात् गणितं न लक्षितम्। विलोलतारकं तस्याः मुखं नायकः गृहीतवान्। तदा रागा प्रेम आवेशकारणात् कृष्णवस्त्रं गलत्तस्ति तदपि तया न लक्षितम्। कीदृशमग्नता स्यात्। अनिर्वाच्यमेतत् वक्तुं न शक्यम्। अनिर्वाच्यस्य तथा एव निर्वाच्यशब्दस्य का अर्थः? अनुभववेद्यः। अनिर्वाच्यमेव एतत्। अत एव बृहदारण्यके अत्येव दृष्टान्तः। यदा प्रियतमां पुरुषः आलिङ्गति प्रियतमः तदा वाक्यम् आन्तरं किमपि न वेद इत्युदाहरणं प्रदत्तम्। ये अश्लीलं मन्वानाः सन्ति ते प्रष्टव्याः सन्ति। किमर्थं? वेदे एव उक्तं। भवतां वेदे वेदः शिवस्य जटायामेव अस्ति इत्युच्यते। गंगा प्रदक्षिणं प्रक्षालयति वेदम्। अस्माभिः यः वेद अग्निमीळे पुरोहितम् अग्निमीळे पुरोहितम् इति कश्चित् कथयति। अपशब्दः एवं झटिति गंगा प्रक्षालयति। एवं न इति शब्दं प्रक्षालयति। एवं शुद्धीकृत्य स्थापयति। तादृशः भवतां वेदः ईदृशम् अश्लीलमर्थं कथयति। किमर्थम्? भवतां तैत्तिरीय स्तन इवा वलम्बते तेन्द्रयोनि। किमर्थमेव उक्तम्? अन्यदृष्टान्त एव नास्ति वा जगति? स्तनैवावलम्बते वृद्धस्तन तस्यास्य वृद्धायासने स्तन इवावलम्बते इत्यादि। एवं अश्लीलं द्रष्टॄणां न श्रुते न कवे। पुरोऽपि रागात् गलितं न लक्षितम्। तर्हि अत्र नायकनायिकयोः यः व्यवहारः सम्भवति सः व्यवहारः चन्द्रे निशायाञ्च आरोपितः दृश्यते। अर्थात् अत्र चन्द्रः नायकवत् निशा नायिकावत् दृश्यते तद्गम्यते। किन्तु नायकनायिकयोः व्यवहारः अत्र न प्रकृतः। चन्द्रवर्णनं प्रकृतम्। अर्थात् नायकनायिकयोः यः वृत्तान्तः अस्ति सः वृत्तान्तः प्रकृतार्थोपस्कारकत्वेन अप्रधानः। उपस्कारकः अयम्। उपस्कार्यः वाच्यार्थः। नायकनायिकयोः अर्थं गृहीत्वा वाक्यार्थग्रहणम् अस्माभिः न क्रियते। संज्ञावर्णनं प्रकृतमस्ति। उपस्कारकः किमुच्यते? उपोद्बलकः। उपस्कार्यः अर्थः वाच्यः जातः। उपस्कारकः अर्थः अस्ति प्रतीयमानः अर्थः नायिका नायक वृत्तान्तरूपः। नायक नायिका वृत्तान्तरूपमर्थं गृहीत्वा न कोऽपि व्यवहरति। नायक नायकयोः वृत्तान्तः इव चन्द्ररात्र्योः
वृत्तान्तः अस्ति इति चंद्ररात्रि वृत्तान्तरूप वाच्यार्थे एव विश्रान्तिः अन्ते। गतोत्तमर्कः इत्यत्र सूर्यः अस्तङ्गतवान् इत्यत्र विश्रान्तिः नास्ति। सन्ध्यावन्दनं कर्तव्यम्, अतः सूर्यास्तम् एवं नास्ति। तत्र व्यङ्ग्यार्थः ततः अग्रे व्यवहारः भवति। व्यङ्ग्यार्थः पुनः वाच्याभिमुखः न भवति। अत्र व्यङ्ग्यः सन्नपि वाच्याभिमुखी। केषाञ्चित् गृहे भर्ता पत्न्यभिमुखी, यत्किञ्चित् कर्तव्यं पत्नीं पश्यति। गुणीभूतव्यङ्ग्यः कुटुम्बं यदस्ति गुणीभूतव्यङ्ग्यः। किन्तु निर्णयादिकमपि स्वयं न करोति। किम् इति पृच्छति, तदा निर्णय एवम् इति वदति। पत्नीं पश्यतु, किन्तु निर्णयं स्वीकरोतु। निर्णयस्वीकारे पृच्छतु, निर्णयं स्वयं करोतु। तथा न क्रियते। ततः यः निर्णयः आगच्छति स एव निर्णयः। गुणीभूतव्यङ्ग्यं कुटुम्बम्। एवं व्यङ्ग्यार्थः वाच्याभिमुखी भवति चेत् काव्यस्य शोभा किञ्चित् क्षीयते। वैदिकानां केचन वैदिकाः भवन्ति खलु, वेदपाठकाः, तेषां गृहे तथा पत्नी एव गृह्यते। दृष्टमस्ति मया बहुत्र दृष्टम्। अत्रापि हावडा परिसरे सर्वत्र देशे अस्माकं प्रदेशे पतिः गुणीभूतव्यङ्ग्यः। भवता दृष्टमस्ति वा? पश्यतु, अत्र व्यङ्ग्यार्थः वाच्याभिमुखी। अस्माकं ध्वनिः न तथा। वाच्यार्थः किं करोति? व्यङ्ग्यं स्वाभिमुखं करोति। अत्र वाच्यार्थः व्यङ्ग्यार्थं स्वाभिमुखम् आक्षिपति। किन्तु गतोत्तमर्कः इत्यादि वाक्ये वाच्यार्थः सूर्य अस्तगमनरूप वाच्यार्थः स्वम् अप्रधानीकृत्य अन्यमर्थमेव प्रधानीकरोति। अतः अलङ्कारेषु ध्वनिकाव्यस्य अन्तर्भावः न युज्यते। अलङ्कारेषु व्यङ्ग्यस्पर्शः नास्तीति न उच्यते अस्माभिः, अस्ति। किन्तु तादृशस्य काव्यस्य अर्थात् वाच्यार्थः एव प्रधानः इति यत् स्थितमस्ति, तादृशस्य समासोक्ताद्यलङ्काररूपकाव्यस्य ध्वनिकाव्ये अन्तर्भावः न शक्यते। जगन्नाथपण्डितापि इत्थमेव कथयति। गुणीभाविता समानम् इति लक्षणमस्ति तस्य उत्तमकाव्यस्य लक्षणम्। सुन्दरता। तथापि किं भवति, सः वाच्याभिमुखी। नायकनायिकयोः यः वृत्तान्तः प्रतीयते, तत् वृत्तान्तप्रतीतिः कथं भवति चेत् नायकनायिकयोः व्यवहार इव निशाचन्द्रयोः व्यवहारः कविना वर्णितः इत्येव तिष्ठति। अतः सुन्दरः व्यङ्ग्यार्थः सन्नपि सः वाच्योपस्कारकः। वाच्याभिमुखी, वाक्यस्य एव पोषकः भवति वाक्यार्थे। गतोक्तमर्थः इत्यत्र इत्थं नास्ति, ब्रह्मधार्मिक इत्यत्र एवं नास्ति। व्यङ्ग्यार्थः पृथगेव तिष्ठति।
पुनः व्यङ्ग्यार्थ उत्पन्नः सन् वाच्याभिमुखी न भवति। अग्रे प्रदर्शयति, बहु सम्यक् प्रदर्शयति। अग्रे च अन्ये श्लोकाः सन्ति। सुन्दरः सन्नपि अप्रधानः। एवं तत्र शाकुन्तले कश्चन श्लोकः अस्ति खलु, भ्रमरस्य वर्णनं करोति। जलापाङ्गां दृष्टिं पश्यति बहुशो वे मधुमती, तत्रापि तथा एव। भ्रमरवृत्तान्ते कामुकवृत्तान्तः आरोपितः दृश्यते। जलापाङ्गां दृष्टिं स्पृशति बहुशो वे पथुमतीम्। रहस्याख्या एव स्वनति मृदुकर्णान्तिकचरः करौ व्याधुन्वत्याः सर्वस्वमदरं वयं तत्त्वान्वेषा मधुकर तथा त्वं खलु कृति। एवमुक्तं रिस्ट्रिक्षन् अस्ति अस्माकम् इति कृत्वा वयं किमपि न कृतवन्तः, तस्मात् वयं हताः। कीदृशी स्थितिः। बहिः किमपि नास्ति, रिस्ट्रिक्षन् एव नास्ति। कथञ्चित् ते धन्या, ते कृतिनः। एवमस्ति। समासोक्त्यलङ्कारः यत्र उक्तौ गम्यते अन्यः अर्थः तत्समानविशेषणैः। सत्य चन्द्रपरकानि विशेषणानि नायके अपि अनुयन्ति, निशापरकानि नायिकायामपि अन्वयं प्राप्नुवन्ति। तस्मात् समासोक्ति, समासेन संक्षेपेण एव उक्तिः कथनम्। कयोः प्रस्तुतस्य अप्रस्तुतस्य च अर्थस्य। अग्रे गच्छामः। इत्यादौ उपोररागेण विलोलकारकम् इत्यादौ व्यङ्ग्येन अनुगतं वाच्यमेव प्राधान्येन प्रतीयते। व्यङ्ग्येन अनुगतं वाच्यम् एव प्राधान्येन प्रतीयते। समारोपित नायिका नायकौ व्यवहारयोः निशा शशिनोः एव वाक्यार्थत्वात्। नायिका नायिकयोः व्यवहारः समारोपितः अस्ति निशायां चन्द्रे। समारोपित नायिका नायकौ व्यवहारयोः निशा शशिनोः वाक्यार्थत्वात् वाच्यमेव प्रधानतया प्रतीयते। वाच्यानुगामी व्यङ्ग्यः इति स्थितम्। कविना अत्र कः अर्थः वर्णनीयः अस्ति? संज्ञावर्णनं कर्तव्यमस्ति। तस्मात् चन्द्रः निशा इत्याद्यार्थः एव प्रधानः, न नायिका न नायकः। अतः वाक्यार्थस्य अन्ततः विश्रान्तिः प्रकृते अर्थे वाच्यार्थे भवति। व्यङ्ग्यः सन्नपि वाच्यानुगामी। अस्माकं ध्वनिकाव्यं न ईदृशम्। वाच्यमेव व्यङ्ग्यानुगामी तद्ध्वनिकाव्यम्। तस्मात् ईदृश अलङ्काररूपकाव्येषु ध्वनिकाव्यस्य अन्तर्भावः न उचितः। आक्षेपेऽपि विशेष आक्षेपिनोऽपि वाच्यस्यैव चारुत्वं प्राधान्येन वाक्यार्थः आक्षेप उक्तिसामर्थ्यादेव ज्ञायते। तथा हि तत्र शब्दोपारूढो विशेषाभिधानेच्छया प्रतिषेधरूपाय आक्षेपः स एव व्यङ्ग्यविशेषम् आक्षिपन् मुख्यं काव्यशरीरम्। श्लोकं दत्तवान् एषः, श्लोकं न प्रदत्तवान्। आक्षेपालङ्कारः इति कश्चन श्लोकः भिन्नार्थे प्रयुज्यते।
आक्षेपालङ्कारः इति कश्चिदस्ति। चन्द्रालोके अस्ति आक्षेप स्वयमुक्तस्य प्रतिषेधो विचारणात्। स्वयं उक्तस्य अर्थस्य किञ्चित् चिन्तनात् परं प्रतिषेधः क्रियते। राजकीय जनाः कुर्वन्ति खलु, अद्य किमपि कथयति श्वः तत् न इति वदति, एवम् आक्षेपः स्वयमुक्तस्य प्रतिषेधः विचारणात्। आक्षेप स्वयमुक्तस्य प्रतिषेधः विचारणात्, प्रतिषेधो विचारणात् इत्यस्ति। श्लोकार्थमस्ति चन्द्रसन्दर्शयात्मानम् अथवास्ति प्रियामुखम्। चन्द्रसन्दर्शयात्मानम् अथवास्ति प्रियामुखम्। हे चन्द्र, कश्चित् प्रियतमः कथयति, हे चन्द्र आत्मानं दर्शय, भवन्तमेव भवान् दर्शयतु। मेघस्य अन्तः यात्राय हे चन्द्र आत्मानं दर्शय। अथवा अस्ति प्रियामुखं, मास्तु मास्तु प्रियायाः मुखं मास्तु, आत्मप्रदर्शनं मास्तु इत्यर्थः। तत् प्रियायाः मुखं चन्द्रवदस्ति इति सादृश्यं व्यङ्ग्यम् अस्ति। प्रियायां मम मुखं चन्द्रमुखं, मत्प्रियायाः मुखं चन्द्रवदस्ति इति अर्थापेक्षया चन्द्रसन्दर्शयात्मानम् अथवास्ति प्रियामुखम् इति वाक्यार्थे एव रमणीयः। तत्रैव सहृदयानां विश्रान्तिः भवति। काव्यं तथा अस्ति खलु, तत् चन्द्रसन्दर्शयात्मानम् अथवास्ति प्रियामुखम्। तदेव सा कथयति आक्षेपेऽपि व्यङ्ग्य विशेष आक्षेपिणः अपि वाक्यस्यैव सारुत्वं प्राधान्येन वाक्यार्थः आक्षेपोक्ति सामर्थ्यादेव ज्ञायते। व्यङ्ग्यस्य आक्षेपिणः वाक्यस्य एव प्रधानता। व्यङ्ग्यमर्थम् आक्षिपति नाम अध्याहरति, स्वाभिमुखं करोति। व्यङ्ग्य विशेषम् आक्षिपति वाक्यार्थः। आक्षेप स्वयमुक्तस्य प्रतिषेधो विचारणात्। चन्द्रसन्दर्शयात्मानम् इति स्टेट्मेण्ट् प्रदत्तम् चन्द्रं प्रति। पुनः स एव तस्मिन् कृते मास्तु प्रियायाः मुखं मास्तु। प्रियायाः मुखं चन्द्रवदस्ति इति अर्थापेक्षया वाक्यविन्यास एव रमणीयः दृश्यते। अर्थात् वाच्यार्थः व्यङ्ग्यम् आक्षिपति, व्यङ्ग्यं स्वाभिमुखं प्रवर्तयति। यतोहि स्वाभिमुखं व्यङ्ग्यार्थः न प्रवर्तते चेत् वाच्यार्थस्य समर्थनं न भवति। किमर्थं प्रियायाः मुखं अस्तु इति सः कथयति, चन्द्रः मास्तु इति कथयति इत्यस्य उत्तरं व्यङ्ग्यद्वारा लभ्यते। किं व्यङ्ग्यं? प्रियायाः मुखं चन्द्रवत् अस्ति, चन्द्र आत्मप्रदर्शनं मास्तु इति वाच्यसमर्थकतया सह तिष्ठति। वाच्य एव समर्थ्यः भवति, व्यङ्ग्यः समर्थकः भवति। समर्थकः दासः, दासा भृत्याः सर्वे स्वामिनं समर्थयन्ति। आनन्दवर्धनस्य चिन्तनं बहु सम्यक्। एवं चिन्तनं ततः पूर्वं न कोऽपि कृतवान्। वाक्यस्यैवचारत्वं प्राधान्येन वाक्यार्थः वाक्यार्थ आक्षेपोक्ति सामर्थ्यादेव ज्ञायते। आक्षेप उक्ति सामर्थ्यादेव तज्ज्ञायते। तथापि तत्र शब्दोपारूढः विशेषाभिधानेच्छया प्रतिषेधरूपाय आक्षेपः
शब्दोपारूढ़ः नाम शब्दतः साक्षात् उक्तः, वाच्यरूपेण उक्तः इत्यर्थः। कः प्रतिषेधः? किमर्थं? विशेषाभिधान इच्छया, विशिष्टं किमपि अत्र वक्तव्यम् इति इच्छया कविः आक्षेपं करोति, स्वयम् उक्तस्य अर्थस्य प्रतिषेधं करोति। प्रतिषेधरूपः आक्षेपः स एव व्यङ्ग्यविशेषम् आक्षिपन् मुख्यं काव्यशरीरम्। आक्षेपरूपी सः वाच्यार्थ एव व्यङ्ग्यविशेषम् अर्थम् आक्षिपति। सः आक्षिपन् वाच्यार्थ एव प्रधानतया काव्यशरीरम् अत्र। अतः आक्षेपालङ्कारे अपि ध्वनिकाव्यस्य अन्तर्भावः न भवति। वयम् अग्रे गच्छामः। चारुत्वोत्कर्षनिबन्धनानि वाच्यव्यङ्ग्ययोः प्राधान्यविवक्षा। कदाचित् काव्ये इत्थमपि भवति, चारुत्वोत्कर्षनिबन्धनानि वाच्यव्यङ्ग्ययोः प्राधान्यविवक्षा। अत्र वाच्यः प्रधानः, व्यङ्ग्यः प्रधानः इत्यादि कथनं कथं भवति इति चेत् प्राधान्यस्य विवक्षा तु चारुत्वोत्कर्षनिबन्धना भवति। यत्र चारुत्वस्य उत्कर्षः दृश्यते, वाच्ये वा व्यङ्ग्ये वा, चारुत्वस्य उत्कर्षः आधिक्यं दृश्यते, सः अर्थः प्रधानः इति वक्तव्यं भवति। उपोडरागेण इत्यादिषु तथा अत्यन्तचारुत्वरूपी अर्थः अन्ते कः भवति? वाच्यार्थे भवति। वाच्यार्थमेव भूषयति व्यङ्ग्यार्थः। तस्मात् भूषितः अर्थः भवति वाच्यार्थः। चारुत्वस्य अन्तिमपरिवर्तनं पुनः वाच्ये भवति। चारुत्वोत्कर्षनिबन्धनानि वाच्यव्यङ्ग्ययोः प्राधान्यविवक्षा यथा अनुरागवती संध्या दिवसस्तत्पुरस्सरः अहो दैवगतिः कीदृक् तथापि न समागमः। कस्य श्लोकः न ज्ञायते? रामायणस्यैव श्लोकः प्रायः। अनुरागवती संध्या दिवसस्तत्पुरस्सरः, समासोक्त्यलङ्कार एव अत्र। अहो दैवगतिः कीदृक् तथापि न समागमः। अत्र सत्यामपि व्यङ्ग्यप्रतीतौ वाच्यस्यैव चारुत्वम् उत्कर्षवदिति तस्यैव प्राधान्यविवक्षा। वाच्यार्थः इत्थमस्ति, संध्यावर्णनमत्र अस्ति। अनुरागवती संध्या, अनुरागः रक्तवर्णः, अनुरागवती संध्या रक्तवर्णवती संध्या दिवसस्तत्पुरस्सरः। दिवसः संध्यायाः पुरतः गच्छति। संध्या पृष्ठतः एवं गच्छति, पुरतः दिवसः गच्छति। कदाचित् बस्यानादिकं तथा भवति अस्माकं। स्टाप् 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 इति वदामि, एवं गच्छति गच्छति, एवं कुर्मः न गच्छति। दिवसस्तत्पुरस्सरः। अनुरागवती संध्या दिवसः पुरस्सरः। अहो दैवगतिः कीदृक्, दैवगतिः कीदृशी अस्ति तथापि न समागमः। प्रतिदिनं संध्या दिवसस्य पृष्ठतः गच्छति, दिवसः अग्रेव गच्छति, तां पृष्ठतः न पश्यति, न तिष्ठति। दैवगतिः कीदृशी? दिवसम् उद्दिश्य एव संध्या गच्छति पृष्ठतः। कीदृशी स्थितिः जाता? अत्र कीदृश अर्थः भवतां प्रतीयते? सहृदयत्वं भवतां कीदृशमिति ज्ञायते इदानीं?
संध्या पृष्ठतः गच्छति, दिवसः अग्रे गच्छति, तयोः मेलनं कदापि न जातम्। मीमांसका वा भवन्तः? मीमांसका चेत् वीर्यार्थानुप्रति, मीमांसकानां वीर्यार्थप्रतिः तेन भवति। केवलम् आलङ्कारिकाणां वैयाकरणानां व्यङ्ग्यार्थप्रतिः अस्ति। वैयाकरणानामस्ति, वैयाकरणाय अस्माकं विद्वांसः प्रथमे विद्वांसो वैयाकरणाः अत्रैव अस्ति, अत्रैव ग्रन्थे। अनुरागवती संध्या स्त्रीलिंग शब्देन नायिका, दिवसः पुल्लिंग शब्दः अस्ति नायकः। अत्र भग्नप्रेम्णोः नायिका नायिकयोः वृत्तान्तः, अर्थात् कञ्चन नायकम् इच्छन्ती नायिका तत्प्राप्त्यर्थं बहु प्रयासं कृतवती आजीवनं, किन्तु तन्नायकलाभः न जातः। लोके एवमस्ति, यथा नायकः नायिकां प्राप्तुम् इच्छति तथा नायिका अपि नायकं प्राप्तुम् इच्छति। एतत् जगद्रहस्यं ज्ञेयम्। तद्दर्शे नायिकापि नायकमन्विष्य गच्छति। भवन्तः केवलं नायकसमानाः इति कृत्वा केवलं नायिकान्वेषणबुद्धिः स्यात्, किन्तु नायिकानां नायकान्वेषणबुद्धिः अस्ति इत्यपि ज्ञेयम्। एवं चिन्तनं नास्ति चेत् व्यङ्ग्यार्थप्रतीतिः दिवसः तत्पुरस्सरः। अयं दिवसः प्रायं न दृष्टवान्, अथवा अस्य इच्छा न स्यात्, अथवा तस्य भिन्नं किमपि लब्धं न ज्ञायते स्यात्, तथापि स्यात्। अत्यन्तं कुरूपाते, अत्यन्तं कुरूपाते न पश्यति। तामपि त्यक्त्वा आगतवान्। समानमेव, पूर्वमपि ट्रै कृतवती अस्ति, प्रातः सन्ध्या सायं सन्ध्या इति दैवगतिः कीदृक् तथापि न समागमः। प्रतिदिनमेवं दृश्यते, किन्तु समागमः न भवति। एटर्नल प्रेमभङ्गः। यदा यदा सृष्टिः भवति तदा तदा एवं भवति। कः कविः इत्थं वर्णयति? समासोक्त्यलङ्कारः। अत्र व्यङ्ग्यप्रतीतिः अस्ति, किन्तु वाक्यस्य एव चारुत्वम् उत्कर्षवत्, उत्कर्षयुक्तवत् चारुत्वम्। संध्यावर्णनं वाल्मीकिरामायणस्य एव पद्यम्। तदा संध्यापरकतया वाक्यार्थः क्रियते, सुन्दरः व्यङ्ग्यार्थः पुनः वाच्यमेव उत्कर्षयति इति कृत्वा व्यङ्ग्यस्य सौन्दर्यं वाच्ये पर्यवसन्नम्। तत्फलात् वाच्यः सुन्दरः। अत्र सत्याम् अभिव्यङ्ग्यप्रतीतौ वाच्यस्यैव चारुत्वम् उत्कर्षवदिति तस्यैव प्राधान्यविवक्षा। तस्मात् वाच्य एव प्रधानः इति कृत्वा अस्मिन् श्लोके अथवा ईदृशेषु श्लोकेषु काव्येषु ध्वनिकाव्यस्य अन्तर्भावः न शक्यते। यथा च दीपकाबन्धुत्यादौ व्यङ्ग्यत्वेनोपमाया प्रतीतौ अपि प्राधान्येन अविवक्षितत्वात् न तया व्यपदेशः तद्वत् अत्रापि द्रष्टव्यः।
दीपकालङ्कारः, अपन्नुवालङ्कारः, नाना अलङ्काराः सन्ति। दीपकालङ्कारस्य लक्षणं भवद्भिः पठितमस्ति प्रायः। वदन्ति वर्ण्यावर्ण्यानां धर्मैक्यं दीपकं बुधाः। वर्ण्यं नाम प्रकृतम्, अवर्ण्यं नाम अप्रकृतं वस्तु। प्रकृतस्य अप्रकृतस्य च अर्थस्य एकः धर्मः कविना वर्णितः चेत् दीपकालङ्कारः भवति। वदन्ति वर्ण्यावर्ण्यानां धर्मैक्यं दीपकं बुधाः। वर्ण्यस्य अवर्ण्यस्य च विषयस्य धर्मैक्यम् एकः सकारणधर्मः दीपकालङ्कारः भवति। दीपकं नाम देहलीदीपन्यायेन। देहलीदीपः यथा प्रकोष्ठद्वयोऽपि दीपयति, तद्वत् एकः साधारणः धर्मः प्रकृतम् अप्रकृतं च अर्थं प्रतिपादयति अथवा व्याप्नोति। प्रकृते अप्रकृते च अर्थे स एव तिष्ठति। तस्मात् दीपकालङ्कारः उच्यते। बहु प्रसिद्धः अलङ्कारः अयं नाट्यशास्त्रे दीपकालङ्कारः। मणिशाणोल्लीडः श्लोकः भर्तृहरिश्लोकः अयं। भर्तृहरि नाम वैयाकरणः न शृङ्गारादिशतकं कृतवान् खलु। नीतिशतकं, शृङ्गारशतकं, वैराग्यशतकं, शतकत्रयं कृतवान्। तस्य श्लोकः नीतिशतके मणिशाणोल्लीढः समरविजयी हेति दलितः कलाशेषश्चन्द्रः सुरतमृदिता बालललना बालवनिता बालललना मदक्षीणो नागः शरदि सरिराश्चानपुलिना तन्मुना शोभन्ते गलित विभवाश्चार्थिषु नृपाः जनाः इत्यस्य नृपाः इति मम आगच्छति। अत्र मणिशाणोल्लीढः शाणोल्लीढः मणिः शाणशिला नाम शिला मणेः किमुच्यते पॉलिश क्रियते पॉलिश सा शिला शाणशिला इत्युच्यते। शाणोल्लीढः शाणेन संगृष्टः शाणशिलया संगृष्टः मणिः रत्नं हेति दलितः। हेतिः नाम आयुधं भवति। आयुधेन क्षतः समर विजयी समरजेता युद्धजेता। शस्त्रेण क्षतः युद्धजेता। कलाशेषः चन्द्रः कलामात्रावशिष्टः चन्द्रः। कलाशेषः कलामात्रावशिष्टः केवलं रेखा मात्रा चन्द्रः। सुरतमृदिता बालललना सुरतकारणेन मर्दिता बालललना तरुणी। मदक्षीणो नागः मदक्षीणः मदजलं यद् उत्पद्यते तदा सः इतस्ततः नर्तनं करोति। यद्यद् वस्तु लभ्यते तत्सर्वं क्षिपति उत्पादयति बहु ध्वंसकार्यं करोति। तत् जलं यदा क्षीयते कुत्रचित् गत्वा तूष्णीं शयनं करोति। मदक्षीणः नागः नागः नाम गजः। शरदि सरिराश्यानपुलिना शरदि शरत्काले सरिराश्यानपुलिना शरदि आश्यानपुलिना सरित् शरत्काले आर्द्रीकृत पुलिनं नाम किं सिकता। आश्यानं नाम किञ्चित् किमुच्यते किञ्चित् आर्द्रता भवति चेत् तस्य एवं घनखण्डखण्डः भवति तत् आश्यानं किञ्चित् आर्द्रीभूतम्
अत एव किञ्चित् घनीभूतं मध्ये मध्ये मध्ये। शरत्काले किं भवति, वृष्टिकालावसानम् इति कारणात् सरितां जलं क्षीयते, तदा तत्र पुलिनप्रदेशः केवलम् आर्द्रप्रायः किञ्चित् घनीभूतः एव दृश्यते। सरित्तु क्षीणा, शरत्काले वृष्टिः न भवति इति कारणात् क्षीयमाणा भवति। आश्यानपुलिना किञ्चित् आर्द्रघनीभूतपुलिनयुक्ता शरत्कालीन सरिक्। पुनः गलितविभवाः अर्थिषु याचकेषु गलितविभवाः प्रदत्तधनाः इत्यर्थः। धनम् अर्पितवन्तः जनाः, दानीपुरुषाः, एते सर्वे एव तनिम्ना शोभन्ते, तनिम्ना कार्श्येन शोभन्ते। मणिः पूर्वमेव बृहत् भवति, यदा चाणशिलया घर्षणं प्राप्नोति तदा लघु लघु क्षीणा क्षीणा भवति, तदा तस्य औज्ज्वल्यं दृश्यते। सर्वेषाम् अर्थानां तथा एव। आयुधेन क्षतः युद्धजेता, क्षतः अस्ति युद्धजेता, सोऽपि कार्श्येन एव शोभते। कलाकेशा चन्द्रा कार्श्येन शोभते, सुरतमृदिता बालबलिता अपि कार्श्येन शोभते। न दृष्टं, पश्यतु परम्। कविवाक्यमस्ति, कविः क्रान्तदर्शनः इति। भर्तृः अनुभवः अस्ति वा न, किन्तु कविः क्रान्तदर्शनः। यास्कमुनिना उक्तमस्ति, मदक्षीणाः एते सर्वे क्षीणाः, कार्श्यं प्राप्ताः। तनिमा नाम कार्श्यं, तनिमन् शब्दः, तनिमा इमनिच् प्रत्ययः, तनिमा तनिम्ना कार्श्येन शोभन्ते। दानिनः अपि तथा, धनं दत्त्वा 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 दारिद्र्यं प्राप्ता चेत् अत्यन्तं शोभन्ते। यथा कालिदासवर्णये रघुमहाराजः मृत्पिण्डमात्रशिष्टधनः आसीत्, तस्य केवलं मृण्मयकुम्भः अवशिष्टः आसीत्। सर्वं दत्तवान्, तस्य हस्ते केवलं मृत्कुम्भः आसीत् अन्ते। हरिश्चन्द्रः पुनः चारुदत्तः इति कश्चित् नायकः दृश्यते भासनाटके, सोऽपि तथा अत्यन्तं श्रीमान्। पूर्वं दानं कृतवान् दरिद्रः संवृत्तः। तनिम्ना शोभन्ते, कार्श्येन एव शोभन्ते। पश्यन्तु, येषु के वर्णनीयाः इति चेत् दानीजनाः अत्र प्रकृताः। विभवः नाम सम्पत्, गलितः विभवः येषां गलितः पतितः नष्टः। नष्टधनाः दानीपुरुषाः तनिम्ना शोभन्ते इति प्रकृतः वाच्यार्थः वर्णनीयः। एतस्य समर्थनार्थम् इतोपि उपोद्बलनार्थं कविः अप्रकृतान् अर्थान् स्वीकृतवान्। के अर्थाः? शाणोल्लीढः मणिः इत्यादयः अर्थाः सन्ति। मदक्षीणो नागः, कलाकेशश्चन्द्रः इत्यादयः अर्थाः अप्रकृताः। प्रकृते अप्रकृते च अर्थे एकः साधारण धर्मः अस्ति तनिमा, कार्श्यम्। वदन्ति वर्ण्यावर्ण्यानां धर्मैक्यं दीपकं बुधा। तनिमा इति एकः एव धर्मः प्रकृतम् अप्रकृतं च अर्थं शोभयति। दीपकालङ्कारः अत्र अस्ति इति उच्यते। अत्रापि दानीपुरुषाणां मणिप्रभृतीनां च मध्ये सादृश्यं विद्यते।
सादृश्यम् अस्ति चेदपि दीपकमुखादेव सौन्दर्यं श्लोकस्य। एकस्यैव धर्मस्य सर्वेषु अर्थेषु अन्वयः यः कल्पितः अस्ति कविना ततः एव शोभा। दीपकमुखादेव सौन्दर्यम्। Thank you.